शुक्लामरद रम्भिष्णं शशिवर्णं चतुर्भुजं प्रसन्नवदनन्द्यायेत् सर्वविघ्नोपशान्तये। ॐ नमो पाता समस्त त्रिदेशद्वारा श्रीपरमेश्वराज्ञे परमेश्वर प्रियतीर्थे अस्य यजमानस्य सति सन्तानं नामदे अस्य सगकुटुम्बाणां जन्माप्तसज्जन्मप्राप्ति दक्षिणापर्यन्तं मध्ये संभाविदानां सर्वेषां पापानां सत्यप अपाने दणत्तम् अस्माकं सगकुटुम्बाणां क्षेमस्य धैर्यवीर्यविजय आयुरारोग्यैश्वर्याणाम् अभिवृत्त्यर्थम् अति उन्नतव्यापार अनुकूल्यादिसिद्ध्यर्थं कोटिकोटिलाभकरसिद्ध्यर्थम् अष्टलक्ष्मीकृपाकटाक्षसिद्ध्यर्थम् समस्तमङ्गलाव्याप्त्यर्थम् समस्तदुरितोपशान्त्यर्थम् धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थम् ज्ञानवैराग्यसिद्ध्यर्थम् पूर्वसङ्कल्पितप्रकारेण नाम जन्मनक्षत्रे जन्मराशिवशात् नाम नक्षत्रे नामराशिवशात् यजमानस्य कुलदेवता अनुग्रहेण जाग्रस्वप्नसुषुप्ति अविस्तास मनोभाकाय कर्मेन्द्रियाणेन्द्रियापाराय च कामक्रोधलोपमोहमदमाचार्य आदिभिः संभाविधानाम् सर्वेषां पापानां निवृत्त्यर्थम् ॐ को मातृकायै नमः। ॐ को देवताभ्यो नमो नमः। ॐ को देवताभ्यो नमो नमः।